वराहं हयग्रीवं नारसिंहं वारिणा स्थापयामि कृष्णं वारिणा स्थापयामि परिमिता पदानि विदुर्ब्राह्मणादेव नीचिणः गुहात्रीणि निहितानेऽङ्गयन्ति तुरीयं वाचा मनुष्या वदन्ति ॐ कृष्णं दामोदरं चन्दनोदकेन स्थापयामि श्रियं चन्दनोदकेन स्थापयामि हरिणीं चन्दनोदकेन स्थापयामि नारसिंहं चन्दनोदकेन स्थापयामि चन्दनोदकेन स्थापयामि हयग्रीवं चन्दनोदकेन स्थापयामि चन्दनोदकेन स्थापयामि ओमारे सहस्रसहस्रकवीनां भूजपुष्टैः स्थापयामि दामोदरं पुण्डरीकं वारिणा स्थापयामि श्रियं वारिणा स्थापयामि हरिणीं वारिणा स्थापयामि नारसिंहं वारिणा स्थापयामि हयग्रीवं वारिणा स्थापयामि वारुणं वारिणा स्थापयामि वाराहं वारिणा स्थापयामि ओम बोहिष्ठावय पुष्पायाश्च पुष्पिणी